श्री विष्णु स्तोत्रम्। नमः कृत्यार्तिनाशाय नमः पुष्करमालिने नमः परमकल्याण कल्याणायादिवेधसे नमः पंकजनेत्राय नमः पंकजनाभये नमः पंकजसंभूति संभवायात्मयोनये श्रियः कान्ताय दान्ताय दान्तदृश्याय चक्रिणे नमः पद्मासि हस्ताय नमः कनकरेतसे तथाम ज्ञानयज्ञाय योगिचिन्त्याय योगिने निर्गुणाय विशेषाय हरये ब्रह्मरूपिणे जगच्च तिष्ठते यत्र जगतो यो न दृश्यते नमः स्थूलातिसूक्ष्माय तस्मै देवाय श्राङ्गिणे यं न पश्यन्ति पश्यन्तो जगदप्यखिलं नरः अपश्यतिर्जगदृश्य दृश्यते हृदि संस्थितः बहिर्ज्योतिर्लक्षयो यो लक्ष्यते ज्योतिषः परः यस्मिन्नेव यतश्चैव यस्य तदखिलं जगत् तस्मै समस्तजगता मम राय नमो नमः। आद्यः प्रजापतिः सोमपि पितॄणां परमं पतिः पतिः सुराणां यस्तस्मै नमः कृष्णाय वेधसे यः प्रवृत्तिर्निवृत्तस्य कर्मभिस्तु विर्जयते स्वर्गापवर्गफलदो नमस्तस्मै गदाभृते यस्तु सच्चित्यमानोऽपि सर्वं पापं व्यपोहति नमस्तस्मै विशुद्धाय परस्मै हरिमेधसे ये पश्यन्त्यखिलाधार मीशानमजमव्ययं न पुनर्जन्म मरणं प्राप्नुवन्ति नमामि तं यो यज्ञो यज्ञपरमे रीजयते यज्ञसंस्थितः तं यज्ञपुरुषं विष्णुं नमामि प्रभुमीश्वरम् गीयते सर्ववेदेषु वेदविर्दिर्विदां गतिः यस्तस्मै वेदवेद्याय नित्याय विष्णवे नमः यतो विश्वं समुद्भूतं यस्मिन् प्रलयमेष्यति विश्वोद्भवप्रतिष्ठाय नमस्तस्मै महात्मने आब्रह्मस्तम्भप्रयत्नं व्याप्तं येन चराचरं मायाजालसमुन्नद्धं तमुपेन्द्रं नमाम्यहं योऽत्रतो यस्वरूपस्थो बिभृत्यखिलमीश्वरः विश्वं विश्वपतिं विष्णुं तं नमामि प्रजापतिं मूर्तं तमोसुरमयं तदिधो विनिहन्ति यः रात्रिजं सूर्यरूपी च तमुपेन्द्रं नमाम्यहं यस्याशिणी चन्द्रसूर्यो सर्वलोकशुभाशुभं पश्यतः कर्म सततं तमुपेन्द्रं नमाम्यहं यस्मिन् सर्वेश्वरे सर्वं सतमेतन्मयोदितं नानृतं तमजं विष्णुं नमामि प्रभुमव्ययं यद्धेतत्सत्यमुक्तं मे भूयश्चातो जनार्दनं सत्येन तेन सकलः पूर्यं तां मे मनोरथः। नमः कृत्यार्तिनाशाय नमः पुष्करमालिने नमः परमकल्याण कल्याणायादिवेधसे नमः पंकजनेत्राय नमः पंकजनाभये नमः पंकजसंभूति संभवायात्मयोनये श्रियः कान्ताय दान्ताय दान्तदृश्याय चक्रिणे नमः पद्मासि हस्ताय नमः कनकरेतसे तथाम ज्ञानयज्ञाय योगिचिन्त्याय योगिने निर्गुणाय विशेषाय हरये ब्रह्मरूपिणे जगच्च तिष्ठते यत्र जगतो यो न दृश्यते नमः स्थूलातिसूक्ष्माय तस्मै देवाय श्राङ्गिणे यं न पश्यन्ति पश्यन्तो जगदप्यखिलं नरः अपश्यतिर्जगदृश्य दृश्यते हृदि संस्थितः बहिर्ज्योतिर्लक्षयो यो लक्ष्यते ज्योतिषः परः यस्मिन्नेव यतश्चैव यस्य तदखिलं जगत् तस्मै समस्तजगता मम राय नमो नमः। आद्यः प्रजापतिः सोमपि पितॄणां परमं पतिः पतिः सुराणां यस्तस्मै
नमः कृष्णाय वेधसे। यः प्रवृत्तैर्निवृत्तस्य कर्मभिस्तु विर्जयते स्वर्गापवर्गफलदो नमस्तस्मै गदाभृते। यस्तु सच्चित्यमानोऽपि सर्वं पापं वयपोहति नमस्तस्मै विशुद्धाय परस्मै हरिमेधसे। ये पश्यन्त्यखिलाधार मीशानमजमव्ययम् न पुनर्जन्म मरणं प्राप्नुवन्ति नमामि तम्। यो यज्ञो यज्ञपरमे रीजयते यज्ञसंस्थितः तं यज्ञपुरुषं विष्णुं नमामि प्रभुमीश्वरम्। गीयते सर्ववेदेषु वेदविर्दिर्विदां गतिः यस्तस्मै वेदवेद्याय नित्याय विष्णवे नमः। यतो विश्वं समुद्भूतं यस्मिन् प्रलयमेष्यति विश्वोद्भव प्रतिष्ठाय नमस्तस्मै महात्मने। आब्रह्मस्तंभ प्रयत्नं व्याप्तं येन चराचरं मायाजालसमुन्नद्धं तमुपेन्द्रं नमाम्यहम्। योऽत्र तोयस्वरूपस्थो बिभृत्यखिलमीश्वरः विश्वं विश्वपतिं विष्णुं तं नमामि प्रजापतिं। मूर्तं तमोसुरमयं तदिधो विनिहन्ति यः रात्रिजं सूर्यरूपी च तमुपेन्द्रं नमाम्यहम्। यस्याशिणी चन्द्रसूर्यो सर्वलोकशुभाशुभं पश्यतः कर्म सततं तमुपेन्द्रं नमाम्यहम्। यस्मिन् सर्वेश्वरे सर्वं सतमेतन्मयोदितं नानृतं तमजं विष्णुं नमामि प्रभुमव्ययम्। यद्धेतत्सत्यमुक्तं मे भूयश्चातो जनार्दनम् सत्येन तेन सकलः पूर्यं तां मे मनोरथः। नमः कृत्यार्तिनाशाय नमः पुष्करमालिने नमः परमकल्याण कल्याणायादिवेधसे। नमः पङ्कजनेत्राय नमः पङ्कजनाभये नमः पङ्कजसम्भूति सम्भवायात्मयोनये। श्रियः कान्ताय दान्ताय दान्तदृश्याय चक्रिणे नमः पद्मासिहस्ताय नमः कनकरेतसे। तथाज्ञानयज्ञाय योगिचिन्त्याय योगिने निर्गुणाय विशेषाय हरये ब्रह्मरूपिणे। जगच्च तिष्ठते यत्र जगतो यो न दृश्यते नमः स्थूलातिसूक्ष्माय तस्मै देवाय श्राङ्गिणे। यं न पश्यन्ति पश्यन्तो जगदप्यखिलं नरः अपश्यतिर्जगदृश्य दृश्यते हृदि संस्थितः। बहिर्ज्योतिर्लक्षयो यो लक्ष्यते ज्योतिषः परः यस्मिन्नेव यतश्चैव यस्य तत्खिलं जगत् तस्मै समस्तजगता मम राय नमो नमः। आद्यः प्रजापतिः सोमपि पितॄणां परमं पतिः पतिः सुराणां यस्तस्मै नमः कृष्णाय वेधसे। यः प्रवृत्तैर्निवृत्तस्य कर्मभिस्तु विर्जयते स्वर्गापवर्गफलदो नमस्तस्मै गदाभृते। यस्तु सच्चित्यमानोऽपि सर्वं पापं वयपोहति नमस्तस्मै विशुद्धाय परस्मै हरिमेधसे। ये पश्यन्त्यखिलाधार मीशानमजमव्ययम् न पुनर्जन्म मरणं प्राप्नुवन्ति नमामि तम्। यो यज्ञो यज्ञपरमे रीजयते यज्ञसंस्थितः तं यज्ञपुरुषं विष्णुं नमामि प्रभुमीश्वरम्। गीयते सर्ववेदेषु वेदविर्दिर्विदां गतिः यस्तस्मै वेदवेद्याय नित्याय विष्णवे नमः। यतो विश्वं समुद्भूतं यस्मिन् प्रलयमेष्यति विश्वोद्भव प्रतिष्ठाय नमस्तस्मै महात्मने। आब्रह्मस्तंभ प्रयत्नं व्याप्तं येन चराचरं मायाजालसमुन्नद्धं तमुपेन्द्रं नमाम्यहम्। योऽत्र तोयस्वरूपस्थो बिभृत्यखिलमीश्वरः विश्वं विश्वपतिं विष्णुं तं नमामि प्रजापतिं। मूर्तं तमोसुरमयं तदिधो विनिहन्ति यः
रात्रिजं सूर्यरूपी च तमुपेन्द्रं नमाम्यहम् यस्याशिनी चन्द्रसूर्यो सर्वलोकशुभाशुभम् पश्यतः कर्म सततं तमुपेन्द्रं नमाम्यहम् यस्मिन् सर्वेश्वरे सर्वं सतमेतन्मयोदितं नानृतं तमजं विष्णुं नमामि प्रभुमव्ययम् यद्धेतत्सत्यमुक्तं मे भूयश्चातो जनार्दनम् सत्येन तेन सकलः पूर्यं तां मे मनोरथः नमः कृत्यार्तिनाशाय नमः पुष्करमालिने नमः परमकल्याणायादिवेधसे नमः पङ्कजनेत्राय नमः पङ्कजनाभये नमः पङ्कजसम्भूति सम्भवायात्मयोनये श्रियः कान्ताय दान्ताय दान्तदृश्याय चक्रिणे नमः पद्मासिहस्ताय नमः कनकरेतसे तथामज्ञानयज्ञाय योगिचिन्त्याय योगिने निर्गुणाय विशेषाय हरये ब्रह्मरूपिणे जगच्च तिष्ठते यत्र जगतो यो न दृश्यते नमः स्थूलातिसूक्ष्माय तस्मै देवाय श्राङ्गिणे यं न पश्यन्ति पश्यन्तो जगदप्यखिलं नरः अपश्यतिर्जगद्दृश्य दृश्यते हृदि संस्थितः बहिर्ज्योतिर्लक्षयो यो लक्ष्यते ज्योतिषः परः यस्मिन्नेव यतश्चैव यस्य तत्खिलं जगत् तस्मै समस्तजगता मम राय नमो नमः आद्यः प्रजापतिः सोमपि पितॄणां परमं पतिः सुराणां यस्तस्मै नमः कृष्णाय वेधसे यः प्रवृत्तिर्निवृत्तस्य कर्मभिस्तु विर्जयते स्वर्गापवर्गफलदो नमस्तस्मै गदाभृते यस्तु सच्चित्यमानोऽपि सर्वं पापं वयपोहति नमस्तस्मै विशुद्धाय परस्मै हरिमेधसे ये पश्यन्त्यखिलाधार मीशानमजमव्ययम् न पुनर्जन्ममरणं प्राप्नुवन्ति नमामि तं यो यज्ञो यज्ञपरमे रीजयते यज्ञसंस्थितः तं यज्ञपुरुषं विष्णुं नमामि प्रभुमीश्वरम् गीयते सर्ववेदेषु वेदविर्दिर्विदां गतिः यस्तस्मै वेदवेद्याय नित्याय विष्णवे नमः यतो विश्वं समुद्भूतं यस्मिन् प्रलयमेष्यति विश्वोद्भवप्रतिष्ठाय नमस्तस्मै महात्मने आब्रह्मस्तम्भप्रयत्नं व्याप्तं येन चराचरं मायाजालसमुन्नद्धं तमुपेन्द्रं नमाम्यहम् योऽत्रतो यस्वरूपस्थो बिभृत्यखिलमीश्वरः विश्वं विश्वपतिं विष्णुं तं नमामि प्रजापतिं मूर्तं तमोसुरमयं तदिधो विनिहन्ति यः रात्रिजं सूर्यरूपी च तमुपेन्द्रं नमाम्यहम् यस्याशिनी चन्द्रसूर्यो सर्वलोकशुभाशुभम् पश्यतः कर्म सततं तमुपेन्द्रं नमाम्यहम् यस्मिन् सर्वेश्वरे सर्वं सतमेतन्मयोदितं नानृतं तमजं विष्णुं नमामि प्रभुमव्ययम् यद्धेतत्सत्यमुक्तं मे भूयश्चातो जनार्दनम् सत्येन तेन सकलः पूर्यं तां मे मनोरथः नमः कृत्यार्तिनाशाय नमः पुष्करमालिने नमः परमकल्याणायादिवेधसे नमः पङ्कजनेत्राय नमः पङ्कजनाभये नमः पङ्कजसम्भूति सम्भवायात्मयोनये श्रियः कान्ताय दान्ताय दान्तदृश्याय चक्रिणे नमः पद्मासिहस्ताय नमः कनकरेतसे तथामज्ञानयज्ञाय योगिचिन्त्याय योगिने निर्गुणाय विशेषाय हरये ब्रह्मरूपिणे जगच्च तिष्ठते यत्र जगतो यो न दृश्यते नमः स्थूलातिसूक्ष्माय तस्मै देवाय श्राङ्गिणे
यं न पश्यन्ति पश्यन्तो जगदप्यखिलं नरः अपश्यतिर्जगदृश्य दृश्यते हृदि संस्थितः बहिर्ज्योतिर्लक्षयो यो लक्ष्यते ज्योतिषः परः यस्मिन्नेव यतश्चैव यस्य तदखिलं जगत् तस्मै समस्तजगता मम राय नमो नमः। आद्यः प्रजापतिः सोमपि पितॄणां परमं पतिः पतिः सुराणां यस्तस्मै नमः कृष्णाय वेधसे। यः प्रवृत्तिर्निवृत्तस्य कर्मभिस्तु विर्जयते स्वर्गापवर्गफलदो नमस्तस्मै गदाभृते। यस्तु सच्चित्यमानोऽपि सर्वं पापं वयपोहति नमस्तस्मै विशुद्धाय परस्मै हरिमेधसे। ये पश्यन्त्यखिलाधार मीशानमजमव्ययं न पुनर्जन्म मरणं प्राप्नुवन्ति नमामि तं। यो यज्ञो यज्ञपरमे रीजयते यज्ञसंस्थितः तं यज्ञपुरुषं विष्णुं नमामि प्रभुमीश्वरम्। गीयते सर्ववेदेषु वेदविर्दिर्विदां गतिः यस्तस्मै वेदवेद्याय नित्याय विष्णवे नमः। यतो विश्वं समुद्भूतं यस्मिन् प्रलयमेष्यति विश्वोद्भवप्रतिष्ठाय नमस्तस्मै महात्मने। आब्रह्मस्तम्भप्रयत्नं व्याप्तं येन चराचरं मायाजालसमुन्नद्धं तमुपेन्द्रं नमाम्यहं। योऽत्रतो यस्वरूपस्थो बिभृत्यखिलमीश्वरः विश्वं विश्वपतिं विष्णुं तं नमामि प्रजापतिं। मूर्तं तमोसुरमयं तदिधो विनिहन्ति यः रात्रिजं सूर्यरूपी च तमुपेन्द्रं नमाम्यहं। यस्याशिणी चन्द्रसूर्यो सर्वलोकशुभाशुभं पश्यतः कर्म सततं तमुपेन्द्रं नमाम्यहं। यस्मिन् सर्वेश्वरे सर्वं सतमेतन्मयोदितं नानृतं तमजं विष्णुं नमामि प्रभुमव्ययम्। यद्धेतत्सत्यमुक्तं मे भूयश्चातो जनार्दनं सत्येन तेन सकलः पूर्यन्तां मे मनोरथः। इति श्री विष्णुस्तोत्रम् श्रीनारायणार्पणमस्तु। ओम श्री नारायणाय नमः।